वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम्। ॐ सरस्वतीं नमस्तुभ्यं वन्दे कामरूपिणीं विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। नमः सभायै, अहं साक्षी भवतां सर्वेषां स्वागतं व्याहरामि। अस्माकं विषयः अस्ति विशिष्टबालकानाम् अवधारणा, अर्थः प्रकारः विशेषता च। अस्माकं निर्देशिकाः वर्तन्ते सुश्री तमन्ना कौशल महाभागाः, ताभ्यः प्रणमाम्यहम्। अस्य प्रयोजनकार्यस्य चत्वारः प्रस्तुतकर्तारः सन्ति। सर्वप्रथमम् अहं साक्षी विशिष्टबालकानाम् अवधारणां प्रस्तौमि। तदनन्तरं राजश्रीभगिन्या विशिष्टबालकानाम् अर्थः, अंकुशेन विशिष्टबालकानां प्रकाराः, पुनश्च अर्पिता भगिन्या विशिष्टबालकानां विशेषता च प्रतिपादयिष्यते। विशिष्टबालकानाम् अवधारणा। विशिष्टशब्दस्य परिचयः। विशिष्टशब्दाः एतादृशैः विशेषकैः अथवा तैः विशेषकैः युक्ताः जनानां कृते कथयते, येन कारणेन व्यक्तिः स्वकीयपरिवेशे स्वकीयवातावरणे च जनानां ध्यानं स्वपक्षे आनयति, जनान् आकर्षयति, विशेषरूपेण उत्कृष्टयति। विशिष्टशब्दस्य व्युत्पत्तिः। वि उपसर्गात् पूर्वकं शास् धातोः निष्पन्नः क्तौ प्रत्ययेन विशिष्टशब्दस्य व्युत्पत्तिः क्रियते, यस्य अर्थः विशेषेण युक्तः इति मन्यते। विशिष्टबालकानाम् अवधारणा। विशिष्टबालकानां विषये ज्ञानात् पूर्वम् अस्मत्सु सामान्यबालकानां विषये ज्ञानम् अत्यन्तमावश्यकं भवति। विद्यालयेषु प्रत्येकसमाजस्य प्रत्येकवर्गस्य विभिन्नपरिवारस्य च बालकाः आगच्छन्ति। ते सर्वे एव विभिन्नभूत्वापि सामान्याः एव भवन्ति। अतः अनेकतासु एकता एतेषां विशेषता भवति इति मन्यते। परन्तु कतिचन एतादृशाः बालकाः अपि भवन्ति ये शारीरिकं, मानसिकं, शैक्षिकं, सामाजिकं च गुणानां दृष्ट्या अन्यबालकेभ्यः भिन्नाः भवन्ति। विशिष्टबालकाः ते भवन्ति येषां शारीरिकं स्वास्थ्यम् एवं आकारः ईदृशः भवति यत् तैः सामान्यकार्यं कर्तुं सामान्यछात्राणाम् अपेक्षया अधिकक्लिष्टता भवति, अधिकं सङ्घर्षमपि करणीयं भवति। यदि ते बालकाः स्वानुरूपविद्यालये स्वानुरूपछात्राणां मध्ये परिवेशे न भवन्ति, तर्हि तेषां शैक्षिकोपलब्धिः कक्षायाः अधिकांशछात्राणां समक्षे तेषां तुलनायां क्षीणा न्यूना च भवति। गिफ्टेड चाइल्ड। येषां बालकानां सामान्यप्रदर्शनमपि उच्चस्तरीयं भवति, तथा च ये अन्येभ्यः भिन्नाः भवन्ति, ते अपि विशिष्टबालकाः एव उच्यन्ते। एतान् बालकान् गिफ्टेड चाइल्ड अपि उच्यन्ते। अत्र भिन्नताशब्दैः न केवलं तेषां न्यूनता प्रदर्श्यते, अपि च तेषां विशेषता अपि शब्दे अस्मिन् निहिता वर्तते। तेषां विशिष्टता सकारात्मकम् अपि भवितुम् अर्हति, नकारात्मकम् अपि भवितुम् अर्हति। स्टैनफोर्ड बिने महोदयस्य अनुसारेण 63,100 इत्यस्य अधिकम् IQ स्तरं येषां बालकानां भवति, ते प्रतिभाशालिनः भवन्ति। किन्तु टर्मन् महोदयस्य अनुसारेण 44,100 इत्यस्य अधिकम् IQ स्तरं युक्ताः बालकाः प्रतिभाशालिनः भवन्ति। क्रशेङ्को महोदयानुसारेण एकः विशिष्टबालकः सः एव भवति यः शारीरिकं, बौद्धिकं, संवेगात्मकं, सामाजिकं च रूपेण सामान्यबुद्धया विकासदृष्ट्या च एतावान् अधिकं विचलितः भवति यत् सः नियमितकक्षाकार्यक्रमैः लाभान्वितः भवितुं न अर्हति।
तथा च विद्यालये एतेषां बालकानां संरक्षणम् अत्यावश्यको भवति। विद्यालयस्य सामान्यव्यवस्थायां तेषां क्षतिपूर्तिः भवितुं न अर्हति। अतः एतेभ्यः बालकेभ्यः समानता न समता आवश्यकी। अधिकांशजनानां भावना एतेषां प्रति दयाकरुणभावयोः भवति। अपि च जनानाम् एतादृशी अवधारणा भवति यत् ते विशिष्टबालकाः कस्मिंश्चित् आश्रिताः भवन्ति। किन्तु वर्तमानसमये एतेऽपि आत्मनिर्भराः भवितुं प्रयत्नरताः सन्ति। अस्माकं समाजोऽपि एतान् बालकान् समाजे स्थानं दातुं यथासम्भवं प्रयत्नं कुर्वन् अस्ति। विशिष्टबालकानां स्मरणशक्तिः उत्तमा, निरीक्षणक्षमता अनुपमा च भवति। एते नवीनविषयाणां ग्रहणं सरलतया कर्तुं शक्ष्यन्ति। विशिष्टबालकानां शिक्षायाः प्रावधानम्। विशिष्टबालकानां कृते शिक्षायाः प्रावधानम् अपि लभ्यते। अस्य प्रावधानस्य उपागमचतुष्टयं वर्तन्ते। प्रथमः उपागमः अस्ति विशेषविद्यालयानां स्थापना। प्रतिभाशाली बालकानाम् आवश्यकतानुसारेण सर्वकारेण द्वारा विशेषविद्यालयानां स्थापना जाता। अस्यां दिशायां सर्वकारेण अथवा राज्यसर्वकारेण कार्यं कृतम्। यथा देहल्यां राजकीयप्रतिभाविकासविद्यालयानां स्थापना कृता, केन्द्रद्वारा सञ्चालितः नवोदयविद्यालयाः इत्यादि। द्वितीयः उपागमः अस्ति त्वरणम्। अल्पकालैव कक्षाम् उत्तीर्य अग्रिमकक्षायां प्रवेशः स्वीकरणम्। अर्थात् बालकाः अल्पकाले अल्पसमये एव एकां कक्षाम् उत्तीर्णं कृत्वा अग्रिमकक्षायां गन्तुं समर्थाः भवन्ति। तृतीयः उपागमः अस्ति तीव्रवर्गोन्नतिः। एकां द्वे च कक्षां विहाय तस्याः अग्रिमकक्षायां प्रवेशस्वीकरणम्। चतुर्थः उपागमः अस्ति संवर्धनम्। अस्मिन् उपागमे उपस्थितपाठ्ये एव विषयवस्तोः मात्रा अथवा क्लिष्टतायाः स्तरं वर्धयन्ते। संवर्धनस्य अपि प्रकारद्वयं भवति। क्षैतिजसंवर्धनम् अर्थात् हॉरिजॉन्टल एनरिचमेंट, पुनः अस्ति लंबवत् संवर्धनम् अर्थात् वर्टिकल एनरिचमेंट। क्षैतिजसंवर्धनम् अर्थात् प्रचाल्यमाने पाठ्यक्रमे एव नवीनक्रियाणां प्रयोगाणां च योजनम्। द्वितीयमस्ति लम्बवत् संवर्धनम्। अत्र प्रचाल्यमाने विषयवस्तोः क्लिष्टतास्तरं वर्धापनम्। अस्तु इत्युक्त्वा अहं विरमामि। अधुना राजश्री भगिनी आगत्य विशिष्टबालकानाम् अर्थविषये वदिष्यति। राजश्री भगिनी। सर्वेभ्यो नमो नमः। मम विषयः अस्ति विशिष्टबालकस्य अर्थः। विशिष्टबालकाः ते भवन्ति ये सामान्यबालकानाम् अपेक्षया भिन्नाः भवन्ति। प्रत्येकबालकः स्वयमेव विशिष्टः भवन्ति, तथापि यदा भवन्तः विशिष्टबालकः इति शब्दात् मुखादिव भवन्ति तदा इदं स्पष्टं भवति एतादृशबालकः यः इतरबालकानाम् अपेक्षया किमपि पृथक् गुणेन विभूषितः तादृशाः बालकानां विषये अत्र उपस्थाप्यते। विशिष्टबालकस्य एतानि विशेषगुणानि भवेत् यत् चिन्तने, अवगमने, शिक्षाग्रहणे, समायोजने च योग्यता भवितुम् अर्हति, यः इतरस्याम् अपेक्षया पृथक् भवन्ति। एतादृश पृथक् गुणानाम् आधारेण विशिष्टबालकानां समूहः तथा उपसमूहः आदि भेदेन वर्गीकर्तुं शक्यते। प्रथमतः बौद्धिकरूपेण विशिष्टबालकः बुद्धेः आधारेण प्रतिभाशाली वा मन्दबुद्धिबालकः। द्वितीयतः सामाजिकरूपेण विशिष्टबालकः कुसमायोजित अथवा समन्वयात्मक बालकः आदि। तृतीयतः शारीरिकदृष्ट्या विशिष्टबालकः शारीरिकक्षमता आधारेण चलनक्रियाक्षमता, दृष्टिबाधा, श्रवणदोष, वाणीदोषयुक्त बालकः। विशिष्ट विद्यार्थी सामान्य बालानाम् अपेक्षया योग्यता, क्षमता, व्यक्तित्व, व्यवहारदृष्ट्या भिन्नाः भवन्ति। विशिष्ट बालकेषु केचन मन्दाधिगतारः, मानसिकरूपेण मन्दाधिगतारः, बालापराधयोः प्रत्ययवन्तः च भवन्ति।
यतो हि एतादृशः समस्त उपसर्गसम्बन्धित बालकानां प्रकृति भिन्नाः भवन्ति। एतदर्थ एतेषां कृते विशिष्ट प्रकार शैक्षिक, मनोवैज्ञानिक एवं सामाजिक व्यवस्था आदीनाम् आवश्यकता भवति। वास्तवरूपेण विशिष्टबालक इति शब्दः एकं बृहत् पदं भवति, यस्मिन् अन्तर्गत विभिन्न असामान्यतायां युक्त बालकानाम् अनेक समूहे समाहित भवन्ति। विभिन्न विद्वांसः एवं मनोवैज्ञानिकाः विशिष्टबालकस्य परिभाषा स्वकीयमतानाम् उपस्थापितवान्। क्रुक्सेक् महोदय मतानुसारेण विशिष्टबालकः सः भवति यः बौद्धिक, शारीरिक, सामाजिक अथवा संवेगात्मकदृष्ट्या सामान्यबुद्धिः तस्मात् भिन्नः भवति विशिष्टबुद्धिः। सः प्रतिदिनं विद्यालयकार्यक्रमेषु पूर्णतया सफलतायां न प्राप्नोति। सः पूर्णशिक्षा तथा पृथक् शिक्षां च इच्छति। टॉन महोदय मतानुसारेण ये बालकाः बौद्धिक, शारीरिक, सामाजिक अथवा मनोवैज्ञानिक दृष्ट्या विशेषतायां भिन्नाः भवन्ति, ते विशिष्टबालकाः कथ्यन्ते। तेषां सर्वाङ्गीण विकासाय विद्यालयेषु नैकाः कार्यक्रमाः आयोज्यन्ते। तेषां गुणवत्तावर्धनाय, योग्यतावर्धनाय च विशेष सहायकरूपेण विधीनां, प्रविधीनां, सिद्धान्तानां च प्रयोगः क्रियते। हेक् महोदय मतानुसारेण सः विशिष्टबालकः भवति यः कोऽपि एक अथवा नैका गुणानां दृष्ट्या सामान्यबालकानां पर्याप्तमात्रेण भिन्नः भवति। क्रिक् महोदय मतानुसारेण विशिष्टबालकः सः भवति यः सामान्यबालकापेक्षया मानसिक, शारीरिक, सामाजिक च क्षेत्रे विशेषः भवति। सः विद्यालयव्यवस्थायां संशोधनं, विशेषसेवा च इच्छति। अनेन सः स्वकीय अत्यधिकक्षमताः उपभोक्तुं शक्नोति। हेरी बाकर महोदय मतानुसारेण विशिष्टबालकः सः भवति यः शारीरिक, मानसिक, संवेगात्मक एवं सामाजिक दृष्ट्या सामान्यगुणेन एतावत् विचलितः भवति, तस्य कृते स्वकीयक्षमता विकासाय शिक्षायाः आवश्यकता भवति। टेलिफोर्ड एवं सावर महोदय मतानुसारेण विशिष्टबालकानां तात्पर्यं भवति यत् ये सामान्यबालकापेक्षया शारीरिक, मानसिक, संवेगात्मक अथवा सामाजिक लक्षणेषु एतावत् भिन्नाः भवन्ति, तेषां योग्यतानुसारेण तेषाम् अधिकतम विकासाय विशेष सामाजिक एवं शैक्षिक सेवायाः आवश्यकता भवति। इत्युक्ते अहं विरमामि। धन्यवादः। अस्तु, धन्यवादः राजश्री भगिनी। इदानीं क्रमे अस्मिन् विशिष्टबालकानां प्रकाराः विषये स्वविचारान् प्रकटयितुम् अहम् अंकुशभ्रातरम् आह्वयामि। गुरु महोदया नमो नमः। तत्पश्चात् सर्वेभ्यो भ्रातरः भगिनश्च नमो नमः। मम विषयो अस्ति विशिष्टबालकानां प्रकारः, यो अहं भवतां समक्षे प्रकटीकरोमि। मम वाचने यदि कापि त्रुटि स्यात् तर्हि क्षमां सम्प्रार्थयेत्। विशिष्टबालकानां प्रकारः। विशिष्टबालकः सामान्यबालकानाम् उपेक्षया भिन्नाः भवन्ति। विभिन्न प्रकारस्य विशिष्टबालकाः परस्परमपि भिन्नाः भवन्ति। मुख्यतः एतेषां वर्गीकरणं भागचतुष्टये क्रियते। विशिष्टबालकाः शारीरिकरूपेण विशिष्टाः, मानसिकरूपेण विशिष्टाः, शैक्षिकरूपेण विशिष्टाः, सामाजिकरूपेण विशिष्टाः। शारीरिकरूपेण विशिष्टाः विकलांग बालकानां शिक्षा अस्माकं लोकतान्त्रिकी आवश्यकता वर्तते। यद्यपि विकलांगानां कृते विशेष शिक्षा प्रति संबंधितः शिक्षाया व्यवस्था जाता। विश्व विकलांगानां जनसंख्या प्रायः 80% विकलांगः विकासशील देशे निवसति। शारीरिक विकलांगतया क्षेत्रे नेत्रहीनः, मूकः, हस्तपादयोः क्षीणः आदि गण्यते। मानसिक रूपेण विशिष्टानां बालकानां श्रेण्यां प्रतिभाशाली, बुद्धिमान, वंचित अथवा मंदगत्या अवबुद्धता बालः, मंदबुद्धि बालकः आयन्ति। प्रतिभाशाली बालकः
एतादृशः बालकाः ये श्रेष्ठतायाः क्षमतायाः बले शैक्षिक उपलब्धि विद्यास्तरे स्थानां प्राप्नुवन्ति अथवा कस्मिंश्चित् विशेष क्षेत्रे यथा कलायां विज्ञान इत्यादिषु ये मानसिक कार्यमपि सरलतया कर्तुं सक्षमः सन्ति। सृजनात्मक बालकः एतादृशाः भवन्ति ये अनुपयोग वस्तूनाम् उपयोगं कुर्वन् उपयोग वस्तूनां निर्माणं कुर्वन्ति नवीन विचाराणां प्रति जागरूकः सजगः भवन्ति। सृजनात्मक बालकैः औषध बुद्धि आवश्यकी। मानसिक रूपेण मंद बालकः मानसिक रूपेण मंदतः अर्थः वर्तते औषधेन न्यूनः मानसिकी योग्यता अर्थात एषां बालकानां बुद्ध्या क्षमता न्यूना अस्ति ते मानसिक रूपेण मंदाः बालकाः आयन्ते। शैक्षिक रूपेण विशिष्टाः शैक्षिक रूपेण तीव्र बालकः शैक्षिक रूपेण वंचित बालकः। अत्र शैक्षिक रूपेण विशिष्टानां बालकानां वर्गीकरणं क्रियते। वर्गीकरणे अस्मिन् भागद्वयं वर्तते। शैक्षिक रूपेण वंचित बालकाः ते भवन्ति ये कक्षायां किञ्चित् तथ्यं पुनरपि बोधनपि न अवगच्छन्ति अपि च प्रायः सामान्य बालकानां सदृशं प्रगतिम् अपि कर्तुम् असमर्थः भवन्ति। शैक्षिक रूपेण तीव्र बालकाः पाठन समये अध्यापकेन पाठितं विषयं सरलतया शीघ्रतया च अवगच्छन्ति। शैक्षिक रूपेण विशिष्ट बालकः स बालकः यः समाजे शक्नोति सः सामाजिक रूपेण विशिष्टः बालकः भवति। बाल अपराधिनः विचलित बालकः बाल अपराधिनः यदा केनचित् बालकेन कश्चन कानून विरोधी अथवा समाज विरोधी कार्यं क्रियते तां स्थितिं बाल अपराधः इत्युच्यते। बाल अपराधः 8 वर्षेभ्यः अधिकः 6 वर्षेभ्यः न्यूनः आयु बालकः क्रियते। हेक महोदयानुसारेण विशिष्ट बालकः सो भवति यः कश्चित् एकः अथवा बहूनां गुणानां दृष्ट्या सामान्य बालकः पर्याप्तं मात्रायां भिन्नः भवन्ति। कुशांक महोदयेन विशिष्ट बालकानां सम्बन्धे विचारं सम्प्रकटयत् यत् विशिष्ट बालकः ते भवन्ति ये सामान्य बौद्धिकं शारीरिकं सामाजिकं संवेगात्मकं च वृद्धः विकास दृष्ट्या एतावत् पृथक् सन्ति यन्ते नियमित सामान्य शैक्षिक कार्ये अधिकः लाभान्वितः भवितुमर्हति। धन्यवादः। अस्तु, धन्यवादः अंकुश भ्राता। अन्तिमे अहं विशिष्ट बालकानां विशेषतां विषयं प्रतिपादितुम् अर्पिता भगिनीम् आह्वयामि। सर्वे नमो नमः। मम विषय नाम विशिष्ट बालकानां विशेषता। समुदायस्य परिवारस्य विद्यालयस्य वातावरणे एतेषां बालानां विकासः समुचितरूपेण प्रभावितः भवति। अध्यापकः सम्पूर्णकक्षाम् अध्यापयति। कक्षायां सर्वे बालाः न समानाः। ये बालाः सामान्यस्तरात् भिन्नाः भवन्ति ते असाधारणबालकाः कथ्यन्ते। एते बालाः प्रतिभावन्तः मन्दमतयः मूर्खाश्चापि भवन्ति। एतेषां बालानां विशेषता इयं भवति यत् एते कक्षाः सामान्यस्तरेण सह समायोजिताः न भवन्ति। अनेन कारणेन अध्यापकाः अपि चिन्तिताः भवन्ति। वयम् असाधारणानां बालकानां श्रेणीविभाजनं निम्नरूपेण कर्तुं शक्नुमः। प्रतिभावन्तः बालाः वा प्रतिभाशाली बालकाः गिफ्टेड चिल्ड्रेन, मन्दमतयः वा मंदबुद्धि बालकाः मेंटली रिटायर्ड चिल्ड्रेन, मंदितमतयः वंचित बालकाः बैकवर्ड चिल्ड्रेन, समस्या बालाः समस्यात्मक बालकाः प्रॉब्लम चिल्ड्रेन। प्रतिभावंत बालकाः वंश परंपराया प्रतिभाशाली बालकाः प्रखर बुद्धियुक्ताः भवन्ति। एषां बालानां बुद्धिलब्धि 30 अधिक 100 ततोधिका वा भवति। ते प्रतिभावन्त इति गण्यन्ते।
प्रतिभावतां बालानां विशेषता। प्रतिभावस्तु बालकेषु अधिकाध्ययनस्य योग्यता भवति। अल्पसमये अधिका पाठ्यसामग्र्या अवबोधनस्य क्षमता भवति। एतेषु बालेषु अधिककालं यावत् वस्तूनि अवधारणस्य योग्यता भवति। अनेन कारणेन चिन्तन मनन कल्पनाशक्तेः विकासः भवति। एतेषु बालेषु विशालशब्दभण्डारः भवति। एते बालकाः अमूर्तचिन्तने अधिका रुचिं शक्नुवन्ति। एते जटिलसमस्यानाम् अवगमने समाधाने च कुशलाः भवन्ति। प्रतिभावान् बालकः स्ववातावरणस्य प्रत्येकवस्तुविषये ज्ञानं कर्तुं वा जिज्ञासु भवति। विद्यालयस्य कार्येषु एतेषां बालकानाम् उदासीनभावः भवति। एते बालकाः सामाजिक-संवेगात्मकदृष्ट्या सुदृढाः भवन्ति। एतादृशानां छात्राणां मन्दबुद्धिछात्रेषु सामान्यबालकेषु च रुचिः न भवति। मन्दमतयः बालाः मेंटली रिटार्डेड चिल्ड्रेन। मंदितमति बालकः मूर्खः भवति। तेषु चिन्तनस्य अवगमनस्य च शक्तिः न्यूना भवति। तेषु बालकेषु मंदितमति बालकाः कथ्यन्ते। मंदमति बालकानां विशेषता। एतेषु छात्रेषु बुद्धिलब्धिः सप्ततितः न्यूना भवति। अधिगमः अतिमन्दगत्या भवति। पुनः पुनः अभ्यासेन अधिगमः सम्भवति। एतेषु बालेषु स्मरणस्य प्रत्यास्मरणस्य च क्षमता न्यूना एव भवति। समस्याः विश्लेषण संश्लेषण क्षमतायाः अभावः भवति। स्वेच्छया कल्पनायाः एते स्वतन्त्ररूपेण कार्यं कर्तुं न शक्नुवन्ति। रुचिः सीमिता भवति। मौलिकरूपेण चिन्तनस्य योग्यताः अभावः भवति। सामाजिक-संवेगात्मकः समायोजनस्य अभावः भवति। विद्यालये असफलकारणेन निराशा भवन्ति। एते बालकाः प्रायः हीनभावनायाः युक्ताः भवन्ति। मंदितमतयः बालकाः। ये बालाः स्वकक्षायां कल्पितं विषयं मध्येतुः अथवा कार्यं कर्तुं मशक्ताः भवन्ति ते मंदितमतयः इति निर्देश्यन्ते। एते स्वकक्षातः अधस्तनकक्षार्थं कल्पितं विषयमपि अध्येतुमशक्ताः वर्तन्ते। समानवयस्भिः अन्यविद्यार्थिभिः स्थलेन शिक्षाविषये न्यूनतामेव वहन्ति। मंदितमतबालकानां विशेषताः। समाजविरोधी कार्याणां प्रवृत्तिः। व्यवहारसम्बन्धी समस्यानामभिव्यक्तिः। वंशपरम्परायाः प्राप्तयोग्यतानां तुलनायां न्यूना शैक्षिकोपलब्धिः।
अधिगमे मन्दगतिः जीवने निराशायाः अनुभवः साधारणशिक्षणविधिभिः शिक्षाग्रहणे असमर्थताः सामान्यविद्यालयस्य पाठ्यक्रमेण लाभे असमर्थता मानसिकरूपेण अस्वस्थः असमायोजितश्च व्यवहारः सामान्यबालकानां सादृशं विद्यालयः कार्येषु प्रगतीकरणस्य योग्यताः अभावः स्वस्तरस्य निम्नस्तरस्य कक्षाः कार्यकरणे असमर्थता समस्यात्मकबालकाः प्रॉब्लम चिल्ड्रन समस्यात्मकबालकाः प्रत्येकस्यां कक्षायां भवन्ति एतेषां प्रमुखं कार्यम् अध्यापकानां कक्षाछात्राणां च बाधनं भवति यस्य बालकस्य व्यवहारे कोऽपि एतादृशी असाधारणः वार्ता भवति येन कारणेन सा समस्यात्मकः भवति स समस्यात्मकबालकाः समस्यात्मकबालकस्य परिभाषा बेल्टिन् महोदयानुसारेण वर्तते समस्यात्मकबालकाः ते बालकाः सन्ति येषां व्यवहारे व्यक्तित्वे वा कस्यापि प्रकारस्य गम्भीरा असामान्यता भवति समस्यात्मकबालकानां विशेषता अस्य बालकस्य बुद्धिलब्धि न्यूना भविष्यति एते बालकाः साधारणबालकैः सह समायोजितैः जटिलतया अनुभवं कुर्वन्ति शिक्षणे रुचिरभावः समस्यात्मकबालकः सामान्यबालकात् मानसिक शारीरिक सामाजिक आदिदृष्ट्या भिन्नः भवति एतेषां बालाम् अल्पविकसिता भवति समाजः एतान् हे दृष्ट्या पश्यन्ति आत्मविश्वासस्य न्यूनता दृश्यते इति उक्त्वा अहं विरमामि धन्यवादः अस्तु धन्यवाद अर्पिता भगिनी अस्माकं विषयः समाप्तः अहं सर्वेषां धन्यवादान् विनतन्ति वयम् एका जिज्ञासा वर्तते विविदिशा आम् आम् साक्षी